श्रीसूर्यप्रातः स्मरणं प्रातः स्मरामि खलु तत्सवितुर्वरेण्यं रूपं हि मण्डलमृचोत्थ तनुर्यजुंसि सामानि यस्य किरणा प्रभवादिहेतुं ब्रह्माहरात्मतमलक्ष्ममचिन्त्यरूपं प्रातर्नमामि तरणिं तनुवाङ्मनोभिः ब्रह्मेन्द्रपूर्वकसुरेरनुतमर्चितं च वृष्टिप्रमोचनविनिग्रहहेतुभूतं त्रैलोक्यपालनपरं त्रिगुणात्मकं च प्रातर्भजामि सवितारमनन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककललात्मककालमूर्ते गोकण्ठबन्धनविमोचनमादिदेवं श्लोकत्रयमिदं भानु प्रातः प्रातः पठेत्तु यः स सर्वव्याधिनिर्मुक्तः परं सुखमवाप्नुयात्। प्रातः स्मरामि खलु तत्सवितुर्वरेण्यं रूपं हि मण्डलमृचोत्थ तनुर्यजुंसि सामानि यस्य किरणा प्रभवादिहेतुं ब्रह्माहरात्मतमलक्ष्ममचिन्त्यरूपं प्रातर्नमामि तरणिं तनुवाङ्मनोभिः ब्रह्मेन्द्रपूर्वकसुरेरनुतमर्चितं च वृष्टिप्रमोचनविनिग्रहहेतुभूतं त्रैलोक्यपालनपरं त्रिगुणात्मकं च प्रातर्भजामि सवितारमनन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककललात्मककालमूर्ते गोकण्ठबन्धनविमोचनमादिदेवं श्लोकत्रयमिदं भानु प्रातः प्रातः पठेत्तु यः स सर्वव्याधिनिर्मुक्तः परं सुखमवाप्नुयात्। प्रातः स्मरामि खलु तत्सवितुर्वरेण्यं रूपं हि मण्डलमृचोत्थ तनुर्यजुंसि सामानि यस्य किरणा प्रभवादिहेतुं ब्रह्माहरात्मतमलक्ष्ममचिन्त्यरूपं प्रातर्नमामि तरणिं तनुवाङ्मनोभिः ब्रह्मेन्द्रपूर्वकसुरेरनुतमर्चितं च वृष्टिप्रमोचनविनिग्रहहेतुभूतं त्रैलोक्यपालनपरं त्रिगुणात्मकं च प्रातर्भजामि सवितारमनन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककललात्मककालमूर्ते गोकण्ठबन्धनविमोचनमादिदेवं श्लोकत्रयमिदं भानु प्रातः प्रातः पठेत्तु यः स सर्वव्याधिनिर्मुक्तः परं सुखमवाप्नुयात्। प्रातः स्मरामि खलु तत्सवितुर्वरेण्यं रूपं हि मण्डलमृचोत्थ तनुर्यजुंसि सामानि यस्य किरणा प्रभवादिहेतुं ब्रह्माहरात्मतमलक्ष्ममचिन्त्यरूपं प्रातर्नमामि तरणिं तनुवाङ्मनोभिः ब्रह्मेन्द्रपूर्वकसुरेरनुतमर्चितं च वृष्टिप्रमोचनविनिग्रहहेतुभूतं त्रैलोक्यपालनपरं त्रिगुणात्मकं च प्रातर्भजामि सवितारमनन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककललात्मककालमूर्ते गोकण्ठबन्धनविमोचनमादिदेवं श्लोकत्रयमिदं भानु प्रातः प्रातः पठेत्तु यः स सर्वव्याधिनिर्मुक्तः परं सुखमवाप्नुयात्। प्रातः स्मरामि खलु तत्सवितुर्वरेण्यं रूपं हि मण्डलमृचोत्थ तनुर्यजुंसि सामानि यस्य किरणा प्रभवादिहेतुं ब्रह्माहरात्मतमलक्ष्ममचिन्त्यरूपं प्रातर्नमामि तरणिं तनुवाङ्मनोभिः ब्रह्मेन्द्रपूर्वकसुरेरनुतमर्चितं च
वृष्टिप्रमोचनविनिग्रहहेतुभूतं त्रैलोक्यपालनपरं त्रिगुणात्मकं च प्रातर्भजामि सवितारमनन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककललात्मककालमूर्ते गोकण्ठबन्धनविमोचनमादिदेवं श्लोकत्रयमिदं भानु प्रातः प्रातः पठेत्तु यः स सर्वव्याधिनिर्मुक्तः परं सुखमवाप्नुयात्। प्रातः स्मरामि खलु तत्सवितुर्वरेण्यं रूपं हि मण्डलमृचोत्थ तनुर्यजुंसि सामानि यस्य किरणा प्रभवादिहेतुं ब्रह्माहरात्मकमलक्ष्ममचिन्त्यरूपं प्रातर्नमामि तरणिं तनुवाङ्मनोभिः ब्रह्मेन्द्रपूर्वकसुरेरनुतमर्चितं च वृष्टिप्रमोचनविनिग्रहहेतुभूतं त्रैलोक्यपालनपरं त्रिगुणात्मकं च प्रातर्भजामि सवितारमनन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककललात्मककालमूर्ते गोकण्ठबन्धनविमोचनमादिदेवं श्लोकत्रयमिदं भानु प्रातः प्रातः पठेत्तु यः स सर्वव्याधिनिर्मुक्तः परं सुखमवाप्नुयात्। प्रातः स्मरामि खलु तत्सवितुर्वरेण्यं रूपं हि मण्डलमृचोत्थ तनुर्यजुंसि सामानि यस्य किरणा प्रभवादिहेतुं ब्रह्माहरात्मकमलक्ष्ममचिन्त्यरूपं प्रातर्नमामि तरणिं तनुवाङ्मनोभिः ब्रह्मेन्द्रपूर्वकसुरेरनुतमर्चितं च वृष्टिप्रमोचनविनिग्रहहेतुभूतं त्रैलोक्यपालनपरं त्रिगुणात्मकं च प्रातर्भजामि सवितारमनन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककललात्मककालमूर्ते गोकण्ठबन्धनविमोचनमादिदेवं श्लोकत्रयमिदं भानु प्रातः प्रातः पठेत्तु यः स सर्वव्याधिनिर्मुक्तः परं सुखमवाप्नुयात्। प्रातः स्मरामि खलु तत्सवितुर्वरेण्यं रूपं हि मण्डलमृचोत्थ तनुर्यजुंसि सामानि यस्य किरणा प्रभवादिहेतुं ब्रह्माहरात्मकमलक्ष्ममचिन्त्यरूपं प्रातर्नमामि तरणिं तनुवाङ्मनोभिः ब्रह्मेन्द्रपूर्वकसुरेरनुतमर्चितं च वृष्टिप्रमोचनविनिग्रहहेतुभूतं त्रैलोक्यपालनपरं त्रिगुणात्मकं च प्रातर्भजामि सवितारमनन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककललात्मककालमूर्ते गोकण्ठबन्धनविमोचनमादिदेवं श्लोकत्रयमिदं भानु प्रातः प्रातः पठेत्तु यः स सर्वव्याधिनिर्मुक्तः परं सुखमवाप्नुयात्। प्रातः स्मरामि खलु तत्सवितुर्वरेण्यं रूपं हि मण्डलमृचोत्थ तनुर्यजुंसि सामानि यस्य किरणा प्रभवादिहेतुं ब्रह्माहरात्मकमलक्ष्ममचिन्त्यरूपं प्रातर्नमामि तरणिं तनुवाङ्मनोभिः ब्रह्मेन्द्रपूर्वकसुरेरनुतमर्चितं च वृष्टिप्रमोचनविनिग्रहहेतुभूतं त्रैलोक्यपालनपरं त्रिगुणात्मकं च प्रातर्भजामि सवितारमनन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककललात्मककालमूर्ते गोकण्ठबन्धनविमोचनमादिदेवं श्लोकत्रयमिदं भानु
प्रातः प्रातः पठेत्तु यः स सर्वव्याधिनिर्मुक्तः परं सुखमवाप्नुयात्। प्रातः स्मरामि खलु तत्सवितुर्वरेण्यं रूपं हि मण्डलमृचोत्थ तनुर्यजुंसि सामानि यस्य किरणा प्रभवादिहेतुं ब्रह्माहरात्मकमलक्ष्ममचिन्त्यरूपं प्रातर्नमामि तरणिं तनुवाङ्मनोभिः ब्रह्मेन्द्रपूर्वकसुरेरनुतमर्चितं च वृष्टिप्रमोचनविनिग्रहहेतुभूतं त्रैलोक्यपालनपरं त्रिगुणात्मकं च प्रातर्भजामि सवितारमनन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककललात्मककालमूर्ते गोकण्ठबन्धनविमोचनमादिदेवं श्लोकत्रयमिदं भानु प्रातः प्रातः पठेत्तु यः स सर्वव्याधिनिर्मुक्तः परं सुखमवाप्नुयात्।